तर्हि भवतीभ्यश्च मदीयांसि भूयांसि नमांसि। कार्यक्रमस्य शुभारंभस्य अव्यवहित पूर्वे सर्वप्रथमम् अहं मंगलाचरणं करोमि। मंगलाचरणम् अस्माकीना वैदिकी परंपरा वर्तते। ताः परंपराः अनुसृत्य अस्मिन् अवसरे मंगलाचरणस्य परंपरा भवतां समेषाम् अहम् उपस्थितकामो अस्मि। मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरोन्मीलितं येन तस्मै श्रीगुरवे नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। नमः भाई। श्री गौरी शंकर स्नातकोत्तर संस्कृत महाविद्यालयस्य आचार्याः डॉक्टर विनय तिवारी महाभागाः अस्य ज्ञानयज्ञ सत्रस्य सह संयोजकत्वेन ये विद्वत्वर्याः समावेताः संरक्षकवर्याः तथा अस्मिन् पटले ये आगन्तुकाः नवागन्तुकाः दर्शकाः संस्कृतानुरागिणः छात्राः शोधच्छात्राः वर्तन्ते। भवतां समेषां संस्कृत सप्ताह दिवसस्य मदीयाः हार्दिक्यः शुभकामनाः। मान्याः, दिवसोऽयम् अत्यन्तं महत्वपूर्णं वर्तते। यतो हि अयं कार्यक्रमः स्वातन्त्र्यस्य अमृत महोत्सवान् अभिलक्ष्य संस्कृत सप्ताह समारोहस्य ज्ञानयज्ञ श्रृंखलायाः एकः कार्यक्रमः वर्तते। परन्तु दिनम् इदम् अत्यन्तं महत्वपूर्णं युक्तियुक्तं पुण्यं च वर्तते। अद्य दिनमस्ति रक्षाबन्धनस्य दिनं। भवन्तः सर्वे जानन्ति एव। दिनमिदं श्रावणपूर्णिमायाः तिथौ भवति। संस्कृतस्य कृते इदं दिनम् अत्यन्तं महत्वपूर्णम् अस्ति। इदं दिनं विश्व संस्कृत दिनं भवति। भारत सर्वकारेण प्रथमः संस्कृत दिवस समारोहः अस्मिन् दिने एव 1969 तमे वर्षे उद्घोषितः। 2000 तमे वर्षे प्रथम संस्कृत दिवस रूपेण प्रथम संस्कृत वर्ष रूपेण दिनमिदं शुभारंभं जातम्। भारतीय ज्ञान परंपरानुसारेण अपि इदं दिनं यज्ञोपवीत धारणस्य दिनं वर्तते। अस्मिन् दिने एव वेदारंभस्य शुभारंभः भविष्यति। अतएव वेदारंभस्य प्रारंभस्य इदं दिनं भवति। आंग्लभाषायां कथ्यते न्यू एकेडमिक ईयर स्टार्ट्स इन गुरुकुल ट्रेडिशन
and this is the first day of new academic year. वस्तुतः भवन्तः सर्वे जानन्ति एव पौष माह पूर्णिमातः श्रावण माह पूर्णिमां यावत् वेदाध्ययनस्य अवकाशः भवति। अस्मिन् दिने एव श्रावण पूर्णिमायाः तिथौ एव अथवा रक्षाबन्धनस्य दिने एव अकादमिक वर्षस्य पुनः शुभारंभं भवति। अतएव भारतीय ज्ञान परंपरायां संस्कृतस्य इदं दिनम् अत्यन्तं महत्वपूर्णं युक्तियुक्तं च। मान्याः अस्मिन् दिने अस्य ज्ञान यज्ञ सत्रस्य मदीयः विषयः वर्तते संस्कृतस्य महत्त्वं सांप्रतिकम् उपादेयत्वं च। संस्कृतस्य महत्त्वं सर्वप्रथमम् इत्यस्मिन् विषये अहं भवतां समेषां समक्षं किञ्चित् वच्मि। मान्याः इयं संस्कृत भाषा अत्यन्तं परिष्कृता पारिमार्जिता भाषा, व्याकरण सम्मता भाषा, लेखन वाचयोः विचलन रहिता भाषा। भवन्तः सर्वे अस्याः भाषायाः व्याकरण दृशा किं वैशिष्ट्यं भवति जानन्ति एव, परन्तु इयं भाषा सार्वभौमिकी भाषा अस्ति, सार्व सांस्कृतिकी भाषा भवति। आंग्ल भाषायाम् उच्यते इयं भाषा ट्रांस रीजनल एंड ट्रांस कल्चरल इति रूपेण भवति। प्राचीन काले यत् किमपि ज्ञानं समग्रे बृहत्तर भारते भवति, तर्हि ज्ञान विज्ञानस्य संवादस्य कृते या भाषा आसीत् सा भाषा तु संस्कृत भाषा। अतएव आंग्ल भाषायाम् उच्यते द संस्कृत वाज द कॉस्मोपॉलिटन लैंग्वेज इन एंशियंट टाइम। संवादस्य भाषा संस्कृत भाषा आसीत् प्राचीन काले बृहत्तर भारते एव। इयं भाषा अत्यन्तं विलक्षणा दिव्या भाषा अस्ति। अतएव सर्वे कथयन्ति संस्कृतं नाम दैवी वाक् अन्वाख्याता महर्षिभिः। तर्हि किमर्थम् इयं भाषा दैवी वाक् रूपेण भवति? इयं भाषा दैवी वाक् रूपेण अस्ति, अस्य कारणमस्ति इयं भाषा अत्यन्तं व्याकरण सम्मत भाषा। लेखने भाषायाः संवादे विचलनं न दरीदृश्यते। अस्यां भाषायां यत् किमपि ज्ञानमस्ति, ज्ञाने जल्पस्य निरसनं भवति, वितण्डायाः निरसनं भवति। युक्त पूर्णेन अस्यां भाषायां ज्ञानस्य आदानं प्रदानं च भवितुं शक्नोति। अतएव इयं भाषा अत्यन्तं दिव्या भाषा वर्तते। अस्यां भाषायामेव भारतस्य संस्कृतिः संरक्षिता वर्तते। भवन्तः सर्वे जानन्ति एव भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा। तर्हि यदि संस्कृति भवति, संस्कृतेः ज्ञानं कुत्र भवति, कुतः संभवति? अस्यां भाषायाम् एव भारतीय संस्कृतेः ज्ञानं समाविष्टं वर्तते। यदि भारतीय संस्कृतेः ज्ञानं करणीयं चेत् तर्हि संस्कृत भाषायाः ज्ञानं विना भारतीय संस्कृतेः सम्यक् रूपेण ज्ञानं न भवितुं शक्यते। अतएव यदि भारतस्य ज्ञानं करणीयं, भारतीय ज्ञान परंपरायाः ज्ञानं करणीयं, किं नाम भारतं, भारतस्य वैशिष्ट्यं किं भवति, तर्हि संस्कृत भाषा एव तस्य द्वारं भवति।
यदि संस्कृत भाषायाः ज्ञानं न भवति तर्हि भारतस्य किं वैशिष्ट्यं भवति, का भारतीया संस्कृतिः भवति, एतेषां ज्ञानं सम्यक् रूपेण न भवति। अतएव संस्कृतस्य इदं वैशिष्ट्यम् अस्ति। यदि भारते भारतीय दर्शनस्य ज्ञानं करणीयं, किं नाम भारतीय दर्शनं, भारतीय भाषा विज्ञानं किं, भारतीय विज्ञानं किं, भारतीय भौतिक विज्ञानं किं, आध्यात्मिक विज्ञानं किं, योग विज्ञानं किं, व्हाट एवर यत्किमपि ज्ञानस्य विज्ञानं करणीयं, तर्हि तेषां मुख्यं स्रोतः संस्कृत पाण्डुलिपयः एव। सर्वं ज्ञानं प्रायः संस्कृत पाण्डुलिपिषु समाविष्टं वर्तते। यदि संस्कृत पाण्डुलिपीनां पाठभेद समीक्षात्मकं संपादनम् अध्ययनं प्रकाशनं भविष्यति तर्हि भारतीय ज्ञान विज्ञानस्य बृहत्तर वाङ्मयस्य प्रकटीकरणं संपूर्णे विश्वस्मिन् भवितुं शक्यते। अतएव भारतस्य वैशिष्ट्यं भारतीय दार्शनिक परंपरायाः ज्ञानं, भारतीय आध्यात्म विज्ञानस्य स्वरूपं, भारतीय काव्य शास्त्रस्य विज्ञानं, भारतीय विज्ञान अथवा भौतिक शास्त्रस्य विज्ञानं यदि करणीयं चेत् तर्हि पाण्डुलिपीनाम् अध्ययनं, पाण्डुलिपीनां प्रकाशनम् अस्माकं दायित्वं भवति। बहवः ग्रन्थाः तु प्रकाशिताः वर्तन्ते, परन्तु ते ग्रन्थाः अत्यन्तं न्यूनातिन्यूनाः सन्ति। भवन्तः सर्वे पाण्डुलिपि संग्रहालयेषु गच्छन्तु, तत्र पश्यन्तु, बहवः पाण्डुलिपि ग्रन्थाः तु अप्रकाशिताः सन्ति। अहं वक्तुं शक्नोमि केवलं 10% मात्रम् एव ग्रन्थाः प्रकाशिताः संस्कृतस्य। 90% ग्रन्थाः तु इदानीमपि अप्रकाशिताः। यदि तेषां ग्रन्थानां प्रकाशनं भविष्यति तर्हि नूनम् एव भारतीय ज्ञान परंपरायाः बृहत्तर स्वरूपम् अस्माकं समक्षे, संपूर्णस्य विश्वस्य समक्षे आगमिष्यति। अतएव संस्कृतस्य इदं वैशिष्ट्यं वर्तते। इयं भाषा न केवलं साहित्यस्य भाषा वर्तते, अपितु ज्ञान विज्ञानस्य भाषा अस्ति। संस्कृतं प्राचीन काले अपि प्रासंगिकम् आसीत्, साम्प्रतिके अपि प्रासंगिकं वर्तते। संस्कृतस्य भाषा याः संरचनां यदि भवन्तः पश्यन्तु, इयं भाषा तु अत्यन्तं वैज्ञानिकी भाषा अस्ति। इयं भाषा विश्वस्य एका अद्वितीया भाषा अस्ति। या भाषा अत्यन्तं विज्ञान सम्मता भाषा वर्तते। संस्कृतस्य स्वरूपस्य विषये अस्माकं प्रधानमन्त्रिणा नरेन्द्र मोदिना मन की बात इति कार्यक्रमे अगस्त मासस्य 2021 वर्षे तमे उक्तं यत् अमृतं संस्कृतं मित्र। भो मित्र, संस्कृतं तु अमृतम् अस्ति। सरसं सरलं वचः। इयं भाषा अत्यन्तं सरसा भाषा अस्ति, अत्यन्तं सरला भाषा अस्ति। एकता मूलकं राष्ट्रे। अस्यां भाषायाम् एव राष्ट्रस्य ऐक्यं भवितुम् अर्हति। एकता मूलकं राष्ट्रे ज्ञान विज्ञान पोषकम्। अस्यां भाषायाम् अथवा अनया भाषया ज्ञानस्य पुष्टिः भवति, विज्ञानस्य अपि च पुष्टिः भवति।
अमृतम संस्कृतम, इदम संस्कृतम तु अमृतम अस्ति। और अमृतम इत्युक्ते किम? अमृतम इत्युक्ते जीवनम एव। अमृतम इत्युक्ते यदि अमृतस्य लक्षणं करणीयं तर्हि अमृतम भवति जीवनम, येन सृष्टि भवति। सृष्टेः कारणं तु जीवनम, जीवनम नाम अमृतम। अतएव इदं संस्कृतं तु अमृतम अस्ति। अनेन अमृतेन एव सृष्टि भवितुम अर्हति। अतएव यदि सृष्टि नास्ति तर्हि किमपि न वर्तते। अतएव संस्कृते एव जीवनं भवति, संस्कृतेन एव सृष्टिः भवति। इयं सृष्टिः न केवलं भारतीय संदर्भे एव प्रासंगिकी वर्तते, अपितु इयं सृष्टिः तु वैश्विकी सृष्टिः वर्तते। तस्याः सृष्टेः मूलं संस्कृतम् अमृतं वर्तते। अतएव संस्कृतस्य स्वरूपं तेन स्पष्टीकृतम् अगस्त मासस्य कार्यक्रमे। संस्कृत दिवसस्य किम उद्देश्यं वर्तते? वयं सर्वे जानीमः, श्रावण पूर्णिमायाः तिथौ एव विश्व संस्कृत दिनं भवति अथवा संस्कृत दिनं भवति। तर्हि अस्य दिनस्य प्रयोजनं किम्? यतो हि प्रयोजनम् अनुद्दिश्य न मन्दोऽपि प्रवर्तते। अतएव अस्य दिनस्य अपि किमपि प्रयोजनं स्यात् एव। तर्हि प्रथमं प्रयोजनम् अस्ति संस्कृत भाषायाः प्रयोग क्षेत्र विस्तारः। संस्कृत भाषायाः कथं प्रयोग रूपेण अस्य विस्तारः भवितुं शक्यते, तर्हि तदभिलक्ष्य एव संस्कृत दिवसस्य समारोहः समायोज्यते संपूर्णे भारते विश्वस्मिन् वा। द्वितीयं प्रयोजनमपि वर्तते संस्कृताध्ययने अधिकाधिक जनानां प्रवेशः। संस्कृत सप्ताहस्य प्रयोजनम् अथवा संस्कृत दिवसस्य प्रयोजनं वर्तते संस्कृतस्य कृते बहवः जनाः संलिप्ताः भवेयुः अथवा संस्कृताध्ययने अपि बहवः जनाः प्रविष्टाः भवन्तु। तेषां कृते उत्प्रेरक रूपेण इदं संस्कृत दिवसं वर्तते। अस्य संस्कृत दिवसस्य अवान्तरम् अपि उद्देश्यं वर्तते। यथा अनेन संस्कृत दिवसेन संस्कृत ज्ञान परंपरायाः अभिज्ञानं स्यात्। संस्कृत ज्ञान परंपरा कीदृशी भवति? संस्कृत ज्ञान परंपरायाः वैशिष्ट्यं किम्? संस्कृत ज्ञान परंपरायाः सांप्रतिकम् उपादेयत्वं किम्? एतस्य ज्ञानार्थम् अथवा एतेषां ज्ञानार्थं संस्कृत दिवसस्य समायोजनस्य अवान्तरम् उद्देश्यं भवन्तः सर्वे वक्तुं शक्नुवन्ति। द्वितीयम् अवान्तरं प्रयोजनम् अस्ति भारतस्य वास्तविकः विरासतः पाण्डुलिपि ग्रन्थः एव। अतएव पाण्डुलिपि ज्ञानानां प्रचारः प्रसारः करणीयः। बहवः पाण्डुलिपि ग्रन्थाः तु संस्कृत भाषायाम् एव। अतएव अनेन समारोहेण पाण्डुलिपिं प्रति जनानां ज्ञानं स्यात्। पाण्डुलिपिं प्रति जनानां मनसि प्रेरणा स्यात्। अतएव संस्कृत दिवस समारोहस्य इदं तु द्वितीयं मुख्यम् अवान्तरं प्रयोजनम्। तर्हि मुख्य रूपेण मया उक्तम् अत्र संस्कृत दिवसस्य प्रमुख रूपेण प्रयोजनं द्विधा।
प्रथमं प्रयोजनं संस्कृत भाषायाः प्रयोग क्षेत्र विस्तारः, द्वितीयं प्रयोजनं संस्कृताध्ययने अधिकाधिक जनानां प्रवेशः। संस्कृत दिवसस्य अवान्तरमपि प्रयोजनं वर्तते। प्रथमं प्रयोजनमस्ति संस्कृत ज्ञान परंपरायाः अभिज्ञानम्, द्वितीयं प्रयोजनमस्ति भारतस्य वास्तविकः विरासतः पाण्डुलिपिग्रन्थः तेषां प्रति सामान्यजनानां मनसि प्रेरणा स्यात्। पाण्डुलिपिग्रन्थस्य अध्ययनस्य कृते, पाठभेद समीक्षात्मक सम्पादनस्य कृते, प्रकाशनस्य कृते जनानां मनसि प्रेरणा स्यात् इति इति संस्कृत दिवसस्य अवान्तरं द्वितीयं मुख्यं प्रयोजनं वर्तते। प्रथमं प्रयोजनं प्रयोग क्षेत्र विस्तारः एव। तर्हि इदानीं प्रयोग क्षेत्र विस्तारस्य कृते वयं सर्वे चर्चां कुर्मः। यत् प्रयोग क्षेत्र विस्तारः कथं भवेत्, तस्य स्वरूपं किं, कथं संस्कृतस्य प्रयोग क्षेत्र विस्तृतः भविष्यति। न केवलं बृहत्तर भारते एव अपितु संपूर्णे विश्वे संस्कृतस्य प्रयोगस्य कृते क्षेत्रः विस्तृतः भवेयुः या भवेत्, अस्य कृते अस्माकं कारणनीतिः स्यात्। तर्हि अस्य कृते एका रणनीतिः भवितुं शक्यते। सरल मानकीकृत संस्कृत संभाषणेन संस्कृत भाषायाः प्रयोग क्षेत्रस्य विस्तारः स्यात्। एनईपी 2020 मध्ये अस्य चर्चा अस्ति। ट्रिपल एस मॉडल कथ्यते आंग्ल भाषायां। सरल मानकीकृत संस्कृत भाषायाः प्रयोगः करणीयः संभाषणेन, पठने, अध्ययने, पाठने, अध्यापने व सिंपल स्टैंडर्ड संस्कृत, सरल मानकीकृत संस्कृत भाषायाः प्रयोगः करणीयः। येन रूपेण संस्कृतस्य क्षेत्र विस्तारः भवेत् अथवा भविष्यति। सहजतया, सरलतया, सम्यक्तया, धारा प्रवाहेण भाषायां प्रभुत्वं करणीयम्। मास्टरी ओवर द लैंग्वेज इति कथयति। सहजतया, सरलतया, सम्यक्तया, धारा प्रवाहेण संस्कृत भाषायाः उपरि प्रभुत्वं स्यादेव। येन रूपेण संस्कृत भाषायाः क्षेत्र विस्तारः साम्प्रतिके युगे भवितुं शक्नोति। अस्य कृते संस्कृत संभाषण प्रशिक्षणम् आवश्यकं भवति। संस्कृत संभाषण प्रशिक्षणेन एव सामान्याः जनाः अपि संस्कृत भाषां सहजतया, सरलतया, सम्यक्तया, धारा प्रवाहेण वक्तुं शक्नुवन्ति, अभिव्यक्ति कर्तुं शक्नुवन्ति। यदि भाषायां प्रभुत्वं न भवति तर्हि विषये प्रभुत्वं कथं भवितुं शक्नोति, अयमेव एकः प्रश्नः इत्यस्य उपरि विचारः करणीयः। यदि वयं सर्वे संस्कृत भाषां न जानीमः, संस्कृत भाषायाः कीदृशी संरचना भवति इत्यस्य ज्ञानं सम्यक् रूपेण न स्यात्, तर्हि संस्कृत विषये किं वर्तते, आंग्ल भाषायाम् उच्यते कंटेंट, तर्हि कंटेंट इत्यस्य ज्ञानं कथं भवितुं शक्यते। बहवः जनाः कथयन्ति संस्कृत भाषायाः ज्ञानं विना अपि कंटेंट इत्यस्य ज्ञानं सेकेंडरी सोर्स द्वारा अथवा टर्शियरी सोर्स द्वारा भवितुं शक्यते, परंतु तत् ज्ञानं तु एकांगिकं ज्ञानं भवति, न तु सर्वांगिकं ज्ञानं। तर्हि यदि सार्वभौमिक रूपेण ज्ञानस्य उपरि अपि यदि प्रावण्यता करणीया, ज्ञानस्य उपरि अपि यदि सम्यक् रूपेण नैपुण्यता प्रापणीया, तर्हि संस्कृत भाषायाः कीदृशी संरचना भवति इत्यस्य ज्ञानं सर्वप्रथमं करणीयम्। पाण्डिचेर्याः श्रीमातुः कथनमस्ति, यथा फ्रांस देशे लब्ध जन्मा प्रत्येकं शिशुः
फ्रेंच भाषां जानीयात् अथवा जर्मन देशे लब्ध जन्म प्रत्येकं शिशुः जर्मन भाषां सम्यक् रूपेण जानीयात् तथैव भारत देशे अपि लब्ध जन्म प्रत्येकं शिशुः संस्कृत भाषाम् अवश्यमेव जानीयात्। इदं कथनं तु पाण्डिचेर्याः श्रीमातुः कथनमस्ति, श्री अरविन्दस्य शिष्या। तर्हि प्रयोग क्षेत्र विस्तारः तु ट्रिपल एस मॉडल द्वारा भवितुं शक्यते। द्वितीयं किम् उद्देश्यं? द्वितीयम् उद्देश्यं वर्तते संस्कृताध्ययने अधिकाधिक जनानां प्रवेशः कथं भवति, कथम अस्मिन् युगे अपि बहवः जनाः संस्कृत भाषां प्रति आकर्षिताः भवन्तु इत्यस्युपरि अपि विचारः करणीयः। तर्हि कथं साम्प्रतिके अधिकाधिक जनानां प्रवेशः संस्कृते भवति, अस्य कृते अपि राष्ट्रीय शिक्षा नीतौ 2020 इति मध्ये विवरणं वर्तते। तद् विवरणमस्ति संस्कृतं संस्कृतेनैव अध्ययनम् अध्यापनम्। यदि संस्कृतम् अस्ति, यदि संस्कृत भाषायाः विषये किमपि अभिप्रेषणं करणीयं चेत् तर्हि संस्कृत भाषायामेव करणीयम्। संस्कृतस्य ज्ञानं संस्कृतेनैव। तर्हि इयं रचना कथयति, अयं सिद्धान्तः अस्ति एसटीएस मॉडल, राष्ट्रीय शिक्षा नीतौ एसटीएस मॉडल, संस्कृत थ्रू संस्कृत, संस्कृतं संस्कृतेनैव अध्ययनम् अध्यापनम्, संस्कृतेन एव अध्ययनम् अध्यापनम् इत्यर्थः। एतादृशी पद्धतिः साक्षात् अध्यापन पद्धत्या संस्कृतस्य शिक्षणं भवति। साक्षात् अध्यापन पद्धतेः स्वरूपं किमस्ति? यदि संस्कृत व्याकरणं सर्वप्रथमं ज्ञानं करणीयं, तदुपरान्तं संस्कृत भाषायाः ज्ञानं करणीयं, तर्हि तु अस्मिन् युगे प्रायः कष्टकरं भवति। अतएव किं करणीयं? संस्कृत भाषायां यत्किमपि ज्ञानम् अस्ति, संस्कृत भाषायां यत्किमपि श्लोकाः सन्ति, गद्यानि भवन्ति, तेषां व्याख्यानं संस्कृत भाषायां कृत्वा तत्रैव व्याकरणस्य परिज्ञानं यदि भवति, व्याकरणस्य शिक्षणं यदि भवति, तर्हि तु संस्कृत भाषायाः सम्यक् ज्ञानं भवितुं शक्यते। व्याकरणेन अथवा व्याकरणात् न भीतिः भवति जनानां मध्ये। अतएव इदं स्वरूपं कथयति, इदं स्वरूपं भवति डायरेक्ट मेथड ऑफ टीचिंग एंड लर्निंग। डायरेक्ट मेथड ऑफ टीचिंग एंड लर्निंग इत्यनेन द्वारा संस्कृत भाषायाम् एव संस्कृतस्य शिक्षणं यदि करणीयं, तर्हि अनेन रूपेण भवति अधिकाधिक जनाः संस्कृतं प्रति अभिप्रेरिताः भविष्यन्ति। तत्र न काचित् विप्रतिपत्तिः। राष्ट्रीय शिक्षा नीति 2020 तथा च संस्कृतम् इत्यस्मिन् विषये, संस्कृतस्य विषये राष्ट्रीय शिक्षा नीतिः अपि कथयति प्राचीन भारतीय सनातन प्रकृष्ट ज्ञान परंपरा चिंतनं च अस्याः शिक्षण नीतेः मार्गदीपको अस्ति। राष्ट्रीय शिक्षा नीतौ इदं स्पष्टं लिखितमस्ति, संस्कृतानुप्राणित अंतर विषयक बहुविषयक पाठ्यक्रमाणां निर्माणं करणीयम्। यत् किमपि अंतर विषयक पाठ्यक्रमाः भवन्ति अथवा बहुविषयक पाठ्यक्रमाः भवन्ति, ते सर्वे पाठ्यक्रमाः संस्कृतानुप्राणिताः एव भवन्तु इति राष्ट्रीय शिक्षा नीतेः मतम्। यदि भारतीय ज्ञान परंपरायाः ज्ञानं न भवति,
भारते पाश्चात्य ज्ञान परंपरायाः ज्ञानमस्ति, परंतु तस्य ज्ञानस्य कृते भारतीयं किं चिन्तनमस्ति? यदि इत्यस्य ज्ञानं नास्ति तर्हि तद् ज्ञानं तु अपूर्णं ज्ञानम्। पाश्चात्य मतस्य ज्ञानं तु करणीयम्। पाश्चात्याः ये सिद्धान्ताः वर्तन्ते तेषां ज्ञानं तु करणीयम्। परन्तु भारते भारतीय ऋषयः तस्य ज्ञानस्य कृते किं चिन्तनं कृतवन्तः, अथवा भारतीय सिद्धान्ताः के सन्ति, तादृशाः सिद्धान्ताः कीदृशाः वर्तन्ते, तेषामपि ज्ञानम् अत्यन्तम् आवश्यकं। तथैव अथवा तदैव ज्ञानस्य सर्वाङ्गीणम् अथवा सम्पूर्णं ज्ञानं स्वरूपम् अस्माकं समक्षे उपस्थितं भविष्यति। अतएव राष्ट्रीय शिक्षा नीति कथयति अंतर्विषयक पाठ्यक्रमाणां निर्माणम् अथवा बहुविषयक पाठ्यक्रमाणां निर्माणं संस्कृतानुप्राणितेन एव स्युः अथवा स्यात्। येन भारतीय ज्ञान परंपरा सहितम् आधुनिक ज्ञान विज्ञानस्य ज्ञानं भवति। छात्राणां मध्ये अशेष चिन्तन पद्धतेः विकासः स्यात्। समग्र विकासोऽपि स्यात्। समग्र विकासः कथं भविष्यति? छात्राणां व्यक्तित्व विकासः कथं संभवति? तर्क संग्रह दीपिकायां वर्तते बालः के बालाः भवन्ति यः ग्रहण धारण पटुः भवति सः बालः भवति। पाश्चात्य चिन्तन पद्धतौ अथवा पाश्चात्य शिक्षा व्यवस्थायां तु ग्रहणस्य स्वरूपं दरीदृश्यते, परंतु धारणस्य स्वरूपं न दरीदृश्यते। ग्रहणम् अपि करणीयं ज्ञानस्य, धारणम् अपि करणीयं ज्ञानस्य। ग्रहण धारणेन एव ज्ञानेन व्यक्तित्वस्य विकासः संभवति। अतएव केवलं ग्रहणम् एव पर्याप्तं न भवति। तर्हि ग्रहणं कथं करणीयं ज्ञानं, धारणं कथं करणीयं ज्ञानम् इत्यस्मिन् विषये अस्माकं ज्ञान परंपरायां सुस्पष्ट रूपेण मतं विमर्शितम्। श्रवणेन मननेन निदिध्यासनेन च ज्ञानस्य ग्रहणं भवति, ज्ञानस्य धारणमपि भवति। यः ग्रहण धारण पटुः भवति सः बालः भवति। यथा भवन्तः सर्वे जानन्ति एव आत्मा वा अरे द्रष्टव्यः। आत्मा इत्युक्ते ज्ञानं साम्प्रतिके युगे। तर्हि ज्ञानं कथं द्रष्टव्यः अथवा ज्ञानस्य बोधः कथं भवति? तस्य कृते प्रविधिः उल्लिखितः वर्तते अस्माकं परंपरायां। श्रोतव्यः, मंतव्यः, निदिध्यासितव्यश्च। श्रवणेन सर्वप्रथमं श्रवणं करणीयं, तदुपरान्तं मननं करणीयं, तदुपरान्तं निदिध्यासनं करणीयं। निदिध्यासनम् इत्युक्ते योगः, ज्ञानस्य साक्षात्कारः करणीयः। यदा ज्ञानस्य साक्षात्कारः भवति योगद्वारा तदैव तद् ज्ञानम् एव अस्माकं व्यक्तित्वे परिलक्ष्यते। तेन ज्ञानेन एव व्यक्तित्व विकासः संभवति। पाश्चात्य ज्ञान परंपरायां तु केवलं ग्रहणस्य स्वरूपं दरीदृश्यते, धारणस्य स्वरूपं न दरीदृश्यते। निदिध्यासनस्य स्वरूपं तु न कुत्रापि दरीदृश्यते भारतीय ज्ञान परंपरातिरिक्तम्। अतएव श्रवणं मननं निदिध्यासनं भारतीय ज्ञान परंपरायाः शिक्षणस्य अध्ययनस्य प्रविधिः वर्तते। अस्य प्रविधेः स्वरूपम् आधुनिके अपि युक्तियुक्तम् अस्ति, आधुनिके अपि साम्प्रतिके वा अपि प्रासंगिकं वर्तते। अतएव
अस्माकं इयम् अयं प्रविधिः न केवलं संस्कृतस्य ये छात्राः भवन्ति तेषां कृते एव अपितु सर्वेषां छात्राणां कृते लाभप्रदाः स्युः इत्यस्य कृते प्रयासः करणीयः। येन श्रवणम् अपि भवतु, मननम् अपि भवतु, निधिध्यासनम् अपि भवतु। संस्कृत ज्ञान परंपरा याः स्वरूपं तु अस्माकं संस्कृत वाङ्मये दरीदृश्यते। अस्माकं संस्कृत वाङ्मयस्य भेदः स्थूलतः द्विधः, शास्त्रं काव्यं च। शास्त्रस्य पुनर्भेदः द्विधः, अपौरुषेयं पौरुषेयं च। अपौरुषेय शास्त्रे भवन्तः जानन्ति एव वेदः आगच्छति, ब्राह्मण ग्रन्थाः आगच्छन्ति, आरण्य ग्रन्थाः आगच्छन्ति, उपनिषद ग्रन्थाः अन्तर्भुनन्ति। तथैव पौरुषेय शास्त्रे अपि पुराणम् आगच्छति, मीमांसा आगच्छति। मीमांसायाः भेदः पुनः द्विधः, पूर्वमीमांसा उत्तरमीमांसा च। तर्करूपेण भारतीय दर्शनस्य कीदृशी परंपरा भवति, तर्हि तर्करूपेण आस्तिकं दर्शनं नास्तिकं दर्शनं च आगच्छति। स्मृतिशास्त्रस्य अपि अंतर्भावः शास्त्रे एव भवति, अर्थात पौरुषेय शास्त्रे एव भवति। अग्रे वर्तते काव्यं। काव्यस्य भेदः पुनः द्विधः, श्रव्यं दृश्यं च। श्रव्यकाव्ये अपि गद्यं पद्यं मिश्रम् अंतर्भुनक्ति। दृश्यकाव्यस्य अपरं नाम तु रूपकं रूपं, नाट्यं च। पुनः नाट्यस्य दशभेदाः। एतद् रूपेण अस्माकं संस्कृत ज्ञान परंपरा सतत गंगा प्रवाह सदृशा वैदिक कालात् समारभ्य इदानीं पर्यन्तम् अविच्छिन्न रूपेण प्रवहति। अविच्छिन्न रूपेण प्रवहति। कथं प्रवहति? सूत्रेण प्रवहति, वार्तिकेन प्रवहति, भाष्येन प्रवहति, टीका ग्रंथेन प्रवहति, पंजिका ग्रंथेन प्रवहति, प्रकरण ग्रंथेन प्रवहति, नवाधुनिक प्रयोगेन चापि प्रवहति। अतएव इयं संस्कृत ज्ञान परंपरा अक्षुणा परंपरा। अस्याम ज्ञान परंपरायां तत्र निरसनं न दरीदृश्यते, तत्र खंडनं न दरीदृश्यते। यथा गंगा वैदिक कालात् समारभ्य इदानीं पर्यन्तम् एव प्रवहति, तथैव अस्माकं संस्कृति ज्ञान परंपरा वैदिक कालात् समारभ्य अद्य पर्यन्तम्, अद्यावधि पर्यन्तम् तथैव प्रवहति। अविच्छिन्ना इयं परंपरा। अस्याम परंपरायाम एव भारतीया संस्कृतिः अंतर्भुनक्ति। भारतीया संस्कृतिः तत्र अस्याम परंपरायाम एव आविर्भूता वर्तते। पुनः प्रश्नः भवति, कीदृशी इयं भारतीया संस्कृतिः? इयं भारतीया संस्कृतिः विश्वस्य या संस्कृतिः भवति तस्याः विलक्षणा वर्तते, अथवा तदेव रूपा इयं संस्कृतिः? तर्हि विद्वांसः कथयन्ति भारतीया संस्कृतिः विलक्षणा संस्कृतिः वर्तते। इयं संस्कृतिः त्यागस्य संस्कृतिः वर्तते। त्यागस्य संस्कृतिः अस्ति, न तु संग्रहस्य संस्कृतिः। पाश्चात्य ज्ञान परंपरायाः या संस्कृतिः अस्ति सा संस्कृतिः तु संग्रहस्य संस्कृतिः अस्ति, संग्रहकरणस्य संस्कृतिः वर्तते। परन्तु अस्माकीना या संस्कृतिः अस्ति सा संस्कृतिः तु त्यागस्य संस्कृतिः अस्ति।
इयं भारतीया संस्कृतिः योगस्य संस्कृतिः अस्ति न तु भोगस्य संस्कृतिः। योग विज्ञानस्य यदि सम्यक रूपेण ज्ञानं करणीयं तर्हि सम्यक रूपेण ज्ञानं तु केवलं भारतीय ज्ञान परंपरया एव भवति। तदपि संस्कृते ये ग्रन्थाः लिखिताः सन्ति तेषां ग्रन्थानां पठनेन अध्ययनेन अध्यापनेन एव योगस्य विज्ञानं किं तस्य स्वरूपस्य सम्यक् रूपेण ज्ञानं भवितुं शक्यते। पातंजल योग दर्शनं तु एकम् एव। बौद्ध दर्शने अपि बौद्ध योगः वर्तते, शैव दर्शने अपि शैव योगः भवति, जैन दर्शने जैन योगः भवति। अतएव अस्माकं ज्ञान परंपरायाम् अपि योगस्य बहूनि स्वरूपाणि भवन्ति। तर्हि तेषां किं स्वरूपमस्ति, किं विज्ञानमस्ति? एतेषां ज्ञानं तु केवलं संस्कृत ग्रन्थस्य पठनेन एव, संस्कृत ग्रन्थस्य अध्ययनेन एव, संस्कृते याः पाण्डुलिपयः वर्तन्ते तेषां तासां समीक्षात्मक सम्पादनेन अध्ययनेन प्रकाशेन वा सम्यक् रूपेण भवितुं शक्यते। योगं तु भारतस्य वैशिष्ट्यं। भारतस्य योगः किं भवति? योगः भारतस्य भवति वयं वक्तुं शक्नुमः यूएसपी, यूनिक सेलिंग प्रोपोजिशन अथवा यूनिक सेलिंग पॉइंट्स। भारतीया इयं संस्कृति ज्ञान मुख्या संस्कृतिः वर्तते, ज्ञान प्रधाना इयं संस्कृतिः। यथा भारतस्य नामकरणमपि भवन्तः पश्यन्तु, भायां रतः, भा इत्युक्ते ज्ञानं, ज्ञाने रतः, ज्ञाने तल्लीनः, ज्ञाने तल्लीनः सः भारतदेशः, अथवा ज्ञाने यः आनन्दम् अनुभवति सः भवति भारतदेशः। अतएव इयं संस्कृतिः ज्ञान प्रधाना संस्कृतिः अस्ति। अस्यां संस्कृतौ पुरुषार्थः वर्तते, पुरुषार्थ चतुष्टयस्य अवधारणा वर्तते। धर्म अर्थ काम मोक्ष एते पुरुषार्थाः। पुरुषार्थ सिद्धये अपि मार्गत्रयं वर्तते। प्रथमं मार्गमस्ति ज्ञानमार्गं, द्वितीयं मार्गं वर्तते कर्ममार्गं, तृतीयं मार्गं वर्तते भक्तिमार्गं। ज्ञानमार्गेण कर्ममार्गेण भक्तिमार्गेण वा पुरुषार्थस्य सिद्धि भवितुं शक्यते। पुरुषार्थस्य सिद्धि अपि भारतीया संस्कृतेः वैशिष्ट्यम्। इयं संस्कृतिः अध्यात्म केन्द्रिता संस्कृतिः अस्ति। अध्यात्म केन्द्रिता संस्कृतिः। इयं संस्कृतिः वसुधैव कुटुम्बात्मिका संस्कृतिः अस्ति। अस्यां संस्कृतौ सर्वधर्म संभावः वर्तते। अतएव सर्वधर्म संभावात्मिका इयं संस्कृतिः। इतोपि अधिकम् इयं संस्कृतिः सनातनी संस्कृतिः अस्ति। इयं संस्कृतिः अविच्छिन्ना संस्कृतिः अस्ति। इयं संस्कृतिः उत्सवात्मिका संस्कृतिः अस्ति। प्रतिक्षणं प्रतिदिनं प्रतिमासं प्रतिवर्षम् अत्र उत्सवः भवति, उत्सवाः भवन्ति एव। इयमपि भारतीय संस्कृतेः इदं वैशिष्ट्यं वैलक्षण्यञ्च। भवन्तः जानन्ति एव संस्कृत ज्ञान परंपरा सतत गंगा प्रवाह सदृशा सनातनी नित्या च। इयं परंपरा नित्या अनादिः अविच्छिन्ना। इयं परंपरा सूत्र वार्तिक भाष्य वृत्त टीका उपटीका पंजिका प्रकरणादि ग्रंथ रूपेण अत्यंतं विस्तृता वर्तते। अतएव अस्मिन् अवसरे संस्कृत दिवस समारोहस्य शुभारंभस्यस्मिन् अवसरे अहं वदामि
कि संस्कृतेन आत्मानम अभिरक्षणम इत्येव पंथाः श्रेयस्करः स्यात् यतो हि अनित्यम तु मानव जीवनम नित्यम पुनः संस्कृतम नित्येन अनित्यस्य रक्षणम न भवितुम अर्हति न तु अनित्येन नित्यस्य अतएव आत्मना संस्कृतस्य रक्षण विषयक पुराणम पंथानम परित्यजेत संस्कृतेन एव आत्मानं रक्षणम भवति अयम एव पंथः श्रेयस्करः वर्तते। अतएव भवन्तः सर्वे संस्कृतं वदन्तु पठने अपि अध्ययने अपि अध्यापनम अपि भवन्तः सर्वे संस्कृत भाषायाम एव कुर्वन्तु अनेन एव संस्कृतेन भवतः या भवतीनां ये सर्वे वर्तन्ते श्रोतारः प्रतिभागिनः अस्मिन् पटले संयुक्ताः सन्ति आत्मानं रक्षणं कुर्वन्तु इति उक्त्वा अहं विरमामि। जयतु संस्कृतं, जयतु अखण्डं भारतं, जयतु भारतीया संस्कृतिः इति शं भूरिशः कोटिशश्च धन्यवादाः। तर्हि इदानीं सभेयं पूर्णताम् एति।